न्ये विशं च पदयेन मौनमो वृक्षे पुराणिकेशे शोरापदयेन मौनमस्तस्य शास्त्रप्रिया भक्तेः नवविधत्वम् उक्तं भागवते यथा श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यमात्मनिवेदनम् इति पुंसार्पिता विष्णौ भक्तिश्चेन्नव लक्षणा क्रियते भगवत्यद्धातन्मन्ये भीतमुत्तमम्

रमक्रीडायाम् इति धातोः घन् प्रत्यये राम इति मूलशब्दं निष्पद्यते तस्मात् रामशब्दात् अष्टवदधातुरप्रत्ययः प्रातिपदिकम् इति इति सूत्रेण प्रातिपदिकसंज्ञायां सौदसमुष्टाभ्यां व्यस्मेभ्यां व्यस्नसिभ्यां व्यस्नसोसां न्यो इत्यनेन स्वादीनामुत्पत्तौ बहुशु बहुवचनम् इति सूत्रेण ए प्रथमा विभक्ते है बहुवचने जस प्रत्यय राम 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 जस इति जाते मीमांसा शास्त्र प्रिय मीमांसा शास्त्र सेवां अवधारय अथ मीमांसा शास्त्रं वेद प्रतिपाद्यः प्रयोजनमत अर्थः धर्मः इति धर्मस्य रक्षणं तथा च वेद प्रतिपाद्य जनमत्वे सति अर्थत्वं धर्मलक्षणं यागे लक्षणसमन्वयः तथा हि ज्योतिष्टोमेण स्वर्गकामो यजेत इति वेदवाक्येन यागः विहितः अतः वेदप्रतिपाद्यत्वं वर्तते यागस्य स्वर्गरूपप्रयोजनसद्भावात्

अलङ्कारशास्त्रे अर्थान्तरन्यासालङ्कारस्य विशिष्टं स्थानम् अस्ति अस्य लक्षणं तु उक्तिरर्थान्तरन्यासः सेवाः यज्ञा प्रोक्तास्ते तु कालाश्रयेण शास्त्रादस्मात् कालबोधो यतः वेदाङ्गत्वं उक्तमस्मात् मूर्तित्वे पञ्च भृतो पुनर्जन्मना पुनर्जन्मन आत्मेत्यात्मविदाङ्कृतिश्चेचितां भक्तामरज्योतिषं रामायणप्रिय रामायणसेवाम् अवधारय पूर्वं रामतपोगनाभिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् वाली निग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम् तपस्वाध्यायनिरतं तपस्वी नारदं परिपत्रच्छवा ययाकिं <t> किता <creative entender>

कोष्ठीश विग्रह सुनिष्ठी वनोद्धत विशिष्टाम्बुचारि जलधे कोष्ठान्तरायित चेष्टागमौ <laughs> परमेष्ठी ऋतत्वम प्रेष्ठार्थसूनुमनु चेष्टार्थमात्मविदधिष्ठो युगन्धसमये श्रेष्ठात्मशृङ्गधृतमास्ताम्बोवाहनवराष्टापदप्रभटनो संगीत सेवाधारया अवधार प्रणमाम्यहं श्रीगौरी सुतम्